स्थिति में हो, शारीरिक बाधा से हो तो उसका ठीक करे भगवान। जय भोलेनाथ परमपिता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युमोक्षीमामृतात्। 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 ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्
उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युर्मोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं
पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीं मां ददात्। ओम नमः शिवाय। हे भोलेनाथ, जो भी इस महामृत्युंजय मंत्र को सुने उसके शरीर की कष्ट, कोई बीमारी विपत्ति दूर करे, धन ऐश्वर्य में उसको प्रगति दे। जय भोलेनाथ। मैं आपसे प्रार्थना करता हूँ जो भी इसको सुने उसके लिए स्वास्थ्य ठीक करें। जय भोलेनाथ। किसी भी बीमारी से पीड़ित हो ठीक करें भोलेनाथ। जय